सर्वत्रैव सदा पुण्या चंद्रभागा महानदी माघ शुक्ल त्रयोदश्याम पुष्य योगे विशेषत पृथिव्याम यानि तीर्थानि य समुद्र सरांसि च चंद्रभागांगमिष्यन्ति माघ शुक्ल त्रयोदशीम पुण्यं वस्त्रापथं प्रोक्तं देवश्च छागलेश्वरः द्वितीया च तथा भौमी तस्याः प्रभव एव च सती देहस्य सरसस्तीर्थं विष्णुपदं सरः क्रमस्वारेति विख्यातम् सर्वकल्मषनाशनम् एतान्यन्यानि च मुने तीर्थान्यनुसराशु वै येषां स्थानेन मुच्यन्ते पापात्मानोऽपि मानवाः इत्युक्तः सत्तथेत्युक्त्वा नीलेन सह यायिना जगामतानि तीर्थानि जातेह पूर्वमेव तु उत्तीर्य यमुनां देवीं तथा देवीं सरस्वतीं कुरुक्षेत्रं तथा दृष्ट्वा सन्नितिर्यत्र विश्रुता तीर्थसन्नयनश्चैव सन्नितिर्भुवि कथ्यते पृथिव्यां यानि तीर्थानि च समुद्रं सरांसि च कृष्णपक्षावसाने वै यत्र यान्ति सदा नघ श्रद्धं यः कुरुते तत्र राहुग्रस्ते दिवाकरे अश्वमेधसहस्रस्य फलं प्राप्नोत्यनुत्तमं सन्निहितां तथा दृष्ट्वा चक्रतीर्थं तथैव च यदर्थं नारदोक्ता गाथा चरति भूतले अहो लोकस्य निर्बन्धम् आदित्यग्रहणं प्रति चक्रतीर्थेन पर्याप्तं ग्रहाद्यशगुणं फलं तन्दृष्ट्वा चक्रतीर्थाख्यं तथा तीर्थं पृथदकं दृष्ट्वा विष्णुपदं पुण्यं तथा चामरप ृपटं शतद्रुं तत्र चोत्तीर्य ऋषिर्गङ्गाञ्च निम्नगाम् अर्जुनाश्रमसाद्य देवसुन्दं तथैव च उत्तीर्य च महाभागां विपाशां पापनाशिनी दृष्ट्वान् सकलं देशं तदा शून्यं स कश्यप दृष्ट्वा समद्रविषयं शून्यं प्रोवाच पन्नगं किमर्थं नीलदेशोऽयं मद्राणां शून्यतां गतः रमणीयः सदैवैष दुर्भिक्षपापवर्जितः नित्यं धान्यधनोपेतस्तन्ममाचक्ष्व पृच्छत नील उवाच भगवन्विदितं सर्वं यथा पूर्वं मया शिशुः पालितः सङ्ग्रहसुतो दैत्यो नाम जलोद्भवः सोऽद्य लब्धवरः पापो ब्रह्मणो व्यक्तयोनितः न मां गणयते दृष्टो
न चाहन्तस्य निग्रहे समर्थो वरदानेन त्रैलोक्याधिपतेः प्रभो तेनेहं सकलं शून्यं मद्रदेशं कृतं प्रभोरुः खादता नरमांसानि दृष्टिना कृतबुद्धिना दार्वभिसार गान्धार जुहुण्डरशकः खशा तङ्गणमाण्डवाश्चैव अन्तर्गिरिबहिर्गिरि एते वै मुख्यतनेतेन देशाशून्यीकृतः प्रभो निग्रहे भगवंस्तस्य कुरु बुद्धिं जगद्धिताम् बृहदश्व उवाच एवमुक्तस्तथेत्युक्त्वा स्नात्वा तीर्थेषु कृत्स्नतः आजगामसती देशम् विमलं ततः सरोत्तमम् तत्र स्नात्वा जगाम मांशु ब्रह्मलोकं सनातनम् पद्भ्यां चक्रमणं त्यक्त्वा स्वरुध्यैव नरोत्तम नीलेन सहितः प्रायान् नागराज्ञा महात्मना तौ गत्वा ब्रह्मसदनं ववन्दतुररिन्दम देवं कमलयोनिं च सङ्गत्या तत्र च स्थितौ वासुदेवेश्वरौ देवा वनन्तं च महामतिं तैस्तु सम्पूजितौ तत्र जलोद्भवविचेष्टितम् कथयामास तुरुभ्यो ततो देवः पितामहः अवोचदेनन्नागेशम् ऋषिञ्चामितविक्रमम् नौ बन्धन्नम् प्रयास्यामो वयं चैतस्य निग्रहे ततस्तं केशवो देवो घातयिष्यत्य संशयम् एतच्छ्रुत्वा हरिः प्रायात् तार्क्ष्येण परवीरः तमन्वयात् वृषारूढो हरो देव्या सहा नघ हंसयानौ गतौ ब्रह्मा नागौ तौ मेघवाहनौ रुध्यैव कश्यपः प्राय श्रुतवांस्तत्पुरन्दरः ततो देवगणैः सार्धम् स यातो यत्र केशव यमोऽग्निर्वरुणो वायु कुबेरो निरृतिस्तथा आदित्यावसवो रुद्रा विश्वे देवामरुद्गणाः अश्विनौ भृगवः साध्यास् तथैवाङ्गिरसः सुताः ऋषयश्च महाभागा गन्धर्वाप्सरसाङ्गणाः देवपत्न्यस्तथा सर्वा देवानां याश्च मातरः विद्याधरगणयक्षाः सागराः सरितस् तथा मकरेण ययौ गङ्गा कूर्मेण यमुना नदी वृषारूढा शतद्रूश्च महिषेण सरस्वती
अश्वारूढा विपाशा च गजारूढा इरावती सिंहेन चंद्रभागा च सिंधुर्व्याघ्रेण पार्थिव देविका गवया रूढा मृगेण सरयूर्नदी मंदाकिनी मनुष्येण पयोष्णी चाप्यजेन तु नर्मदा च मयूरेण सारंगेण च गोमती गोदावरी च मेषेण तथा हंसेन कंपना बकेन गंडकी राजन कावेरी उष्ट्रगा तथा नक्रेणेक्षुमती पुण्या सीता पुण्या बलाकया चमरेण च लौहित्यो वंश्युः क्रोधेन सत्वरः लादिनी जीव जीवेन रादिनी कुक्कुटेन च पावन्यपितुरंगेण शोणः सर्पगतस्तथा मेघेन कृष्णवेणी च भुवेन सशकेन च एताश्चान्याश्च या नद्यः प्रययुर्वाहनैः स्वकैः अनुजग्मुर्जगन्नाथं हरिं यद्धति दृक्षया नौ बन्धनमथासाद्य केशवो वै व्यवस्थितः देवानुयात्रानिनादं श्रुत्वा दैत्योऽपि दुर्मतिः जले त्ववध्यमात्मानं विदित्वा न विनिर्गतः अनिर्गतं तन्तु तदा विज्ञाय मधुसूदन नौबन्ध एव मुदितो विवेशाथ सुरैः सह नौबन्ध शिखरे रुद्रो दक्षिणे शिखरे हरि उत्तरे शिखरे ब्रह्मा तेषामन्वसुरा सुरा एवन्ते विविशुः शैले ततो देवो जनार्दन अनन्तमाहधर्मात्मा वधार्थं दानवस्य तु कुरुष्वलाङ्गलेन त्वं विदार्याद्य हिमाचलम् इदं सरोवरं दिव्यं निस्तोयं शीघ्रमेव तु बृहदश्व उवाच।